इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्तां। प्रवाचकः ललितमोहनः तिवारी। आदौ मुख्यवार्ताः। प्रधानमंत्री नरेंद्र मोदी अद्य उत्तरप्रदेशस्य आजमगढ़ मंडले 34,000 कोटि रूप्यकाणां विकासपरियोजनानाम् उद्घाटनं शिलान्यासः च कृतवान्। अपि च प्रशासनं देशस्य यूनां कृते जीविकोपार्जनं शिक्षां च प्रदातुं निरन्तरं कार्यं कर्तुं प्रयासरतो वर्तते। प्रधानमंत्री श्री नरेंद्र मोदी अद्य अंतर्जालीय पटल माध्यमेन छत्तीसगढ़ राज्ये महतारी वंदन योजनायाः शुभारम्भं कृतवान्। भारतेन अद्य नवदिल्ल्यां यूरोपीय मुक्त व्यापार संघेन EFTA इति समवायेन सह आर्थिक व्यापार संधिपत्राणि हस्ताक्षरितानि। भारतीय ऋतुविज्ञानानुसारम् आगामि सोमवासरतः हिमालयस्य पश्चिमवर्ती क्षेत्रेषु हिमपातः संभाव्यते। अपि च धर्मशालायां क्रीडिते क्रिकेट निकष स्पर्धायां भारतेन इंग्लैंड दलं पराजित्य भारतीय क्रिकेट परिषद इत्यस्य श्रेण्यां प्रथमं स्थानं प्राप्तम्। अथ वार्ताः विस्तरेण। प्रधानमंत्री नरेंद्र मोदी अद्य उत्तरप्रदेशस्य आजमगढ़ मंडले 34,000 कोटि रूप्यकाणां विकासपरियोजनानाम् उद्घाटनं शिलान्यासः च कृतवान्। सः अवदत् यत् ते 2047-2020 भारतं विकसितं कर्तुं पूर्णरीत्या कार्यं कुर्वन्ति। असौ प्रोक्तवान् यत् प्रशासनं देशस्य यूनां कृते जीविकोपार्जनं शिक्षां च प्रदातुं निरन्तरं कार्यं कर्तुं प्रयासरतो वर्तते। सः अवदत् यत् नागरिकेभ्यः अवसरं प्रदातुं सर्वकारः कार्यं कुर्वन् अस्ति। यद्यपि एतत् कार्यं 30 वर्षाणि पूर्वं कर्तव्यमासीत्। श्रीमोदिना प्रोक्तं यत् विपक्षदलेन पूर्वाञ्चले बहुदशकानि यावत् जातिवादस्य तुष्टीकरणस्य च राजनीतिः कृता। परञ्च विगत 10 वर्षेषु अस्मिन् क्षेत्रे विकासकार्याणि विहितानि सन्ति। विगत 7 वर्षेषु विकासस्य गतिः वर्धिता अस्ति। प्रधानमंत्री देशे सर्वत्र 15 विमानस्थानक परियोजनानां शिलान्यासः उद्घाटनं च कृतवान्। एतेषां परियोजनानां व्ययः 800,900 रूप्यकात्मकानां वर्तते। श्री मोदी पुणे, कोल्हापुर, ग्वालियर, जबलपुरम, दिल्ली, लखनऊ, अलीगढ़, आजमगढ़, चित्रकूट, मुरादाबाद, श्रावस्ती, आदमपुर इत्यादीनां विमान स्थानकानां 12 भवनानाम् उद्घाटनं चापि विहितवान्। सः कदपा, हुगली, बेलागवी विमानस्थानकानाम् आधारशिलां चापि स्थापयत्। प्रधानमंत्री श्री नरेंद्र मोदी अद्य अंतर्जालीय पटल माध्यमेन छत्तीसगढ़ राज्ये महतारी वंदन योजनायाः शुभारम्भं कृतवान्। अस्याः योजनायाः प्रथमे चरणे 70,00,000 महिलानां कृते 700 कोटिमिताः रूप्यकाः अंतर्जालीय पटल माध्यमेन प्रदत्ताः। कार्यक्रमं संबोधयन् सः प्रोक्तवान् यत् प्रशासनं देशस्य 3 कोटि महिलाः लखपति दीदी इति विधातुं संकल्पितः वर्तते। अनया परियोजनया एताः महिलाः सशक्ताः जाताः सन्ति। असौ प्रोक्तवान् यत् ड्रोन दीदी योजना इत्यस्यान्तर्गतं प्रशासनं न केवलं ड्रोन इति यन्त्रं प्रदास्यति, अपितु यन्त्रचालनस्य प्रशिक्षणम् अपि प्रदास्यति। अनेन माध्यमेन महिलाः सौविध्येन कृषिकार्यं सरलतया कर्तुं शक्ष्यन्ति। छत्तीसगढ़ प्रशासनस्य महतारी वंदन योजनान्तर्गतं 70,00,000 महिलानां कृते प्रत्येकमासे 1,000 रूप्यकाणि प्रदास्यन्ते। भारतेन अद्य नवदिल्ल्यां यूरोपीय मुक्त व्यापार संघेन EFTA इति समवायेन सह आर्थिक व्यापार संधिपत्राणि हस्ताक्षरितानि। एतानि हस्ताक्षरितानि वाणिज्योद्योग मंत्री पीयूष गोयलस्य उपस्थितौ जातानि। अस्मिन् अवसरे श्री गोयलः अवदत् यत् यूरोपीय मुक्त व्यापार संघस्य देशाः भारते 100 कोटि रूप्यकाणां निवेशं करिष्यन्ति। अनेन अनेकैः जीविकोपार्जनस्य अवसराः सृज्यन्ते। एतेषु देशेषु आइसलैंड, लिechtenstein, नॉर्वे, स्विट्जरलैंड च सन्ति। संस्कृतवार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव अयं कार्यक्रमः आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in इत्यत्र अथ न्यूज ऑन एआईआर चल दूरभाषीय तंत्रांशे अपि उपलब्धो भविष्यति।
प्रवर्तन निदेशालयेन धनस्य अवैध प्रवञ्चनायां सिकतायाः अवैध प्रकरणे च राष्ट्रीय जनता दलस्य प्रमुखस्य लालू प्रसाद यादव इत्यस्य घनिष्ठ सहयोगिनः सुभाष प्रसाद यादवस्य विविधेषु स्थानेषु सहसान्वीक्षणं विहितम्। यः निदेशालयेन पटना जनपदे सुभाष प्रसादस्य विभिन्नेषु स्थानेषु सहसा निरीक्षणं कृतम् आसीत्। अस्मिन् अन्वीक्षणे 2 कोटि रूप्यकाणि धनपीठरूपेण प्राप्तानि। इदं दृष्ट्वा निदेशालयद्वारा सुभाष यादव अद्यैव निगृहीतः। निदेशालयेन विशेषन्यायालये तस्य प्रस्तुतिः कृता आसीत्। अत्र सः न्यायिक निग्रहणे पटना नगरस्य बेऊर इति कारागारे प्रेषितः अस्ति। ध्यातव्यम् अस्ति यत् निदेशालयद्वारा किञ्चित् वर्षपूर्वम् आयकर विभागस्य एकां प्राथमिकीम् आधृत्य इदं प्रकरणं पञ्जीकृतम् अस्ति। पाकिस्तान पीपल्स पार्टी इति दलस्य सहाध्यक्ष आसिफ अली जरदारी पाकिस्तान देशस्य 14 राष्ट्रपतिरूपेण निर्वाचितः। श्री जरदारी पाकिस्तान पीपल्स पार्टी पाकिस्तान मुस्लिम लीग नवाज इत्युभयोः दलयोः संयुक्तरूपेण प्रत्याशी आसीत्। तस्य प्रतिद्वन्द्वी महमूद खान अचकजई इति सुन्नी इत्तेहाद काउंसिल इति दलस्य प्रत्याशी आसीत्। नेशनल असेंबली अपि च सीनेट इत्यत्र श्री जरदारी द्वारा 55,200 मतानि प्राप्तानि। तत्रैव तस्य प्रतियोगिभिः 19,100 मतानि अवाप्तानि। अद्य पश्चिम बंगाले तृणमूल कांग्रेस इति शासितदलस्य जनगर्जन सभा कोलकाता नगरस्य ब्रिगेड परेड ग्राउंड इत्यत्र अभवत्। अस्यां सभायामेव तृणमूल कांग्रेस इति दलस्य अध्यक्षया ममता बनर्जी द्वारा आगामी लोकसभा निर्वाचनम् अभिलक्ष्य 42 प्रत्याशिनाम् उद्घोषणा कृता। सूच्यौ उद्घोषितानां प्रत्याशिनां कृष्णनगर लोकसभा क्षेत्रात् महुआ मोइत्रा, जादवपुर क्षेत्रात् सायोनी घोषः, दार्जिलिंग क्षेत्रतः गोपाल लांबा, डायमंड हार्बर क्षेत्रतः अभिषेक बनर्जी, आसनसोल क्षेत्रात् शत्रुघ्न सिन्हा, बेरहापुर लोकसभा क्षेत्रात् यूसुफ पठान इत्येषां नामानि विशेषरूपेण उल्लिखितानि सन्ति। राष्ट्रपतिः द्रौपदी मुर्मू श्वस्तन मॉरिशस इति देशस्य यात्रार्थं प्रयास्यति। राष्ट्रपतिः अस्य मासस्य 12 दिनाङ्के मॉरिशस इति देशस्य राष्ट्रियदिवसोत्सवे मुख्यातिथित्वेन प्रतिभागितां विधास्यति। अस्मिन् अवसरे भारतीय नौसेनायाः एकं सैन्यदलम् अपि पोतयानद्वयेन सह प्रतिभागितां करिष्यति। अस्यां 3 दिवसीय यात्रायां राष्ट्रपतिः मुर्मू मॉरिशस देशस्य राष्ट्रपतिना पृथ्वीराज सिंह रूपन अथ च प्रधानमन्त्रिणा प्रविन्द कुमार जुगनाथ इत्यमुना सह द्विपक्षीय वार्ताम् अपि विधास्यति। एतदतिरिच्य राष्ट्रपतिः मॉरिशस नेशनल असेंबली इत्यस्य अध्यक्षेन मॉरिशस सर्वोच्च न्यायालयस्य मुख्य न्यायाधीशेन सह मेलनं च अपि करिष्यति। केंद्रीय अल्पसंख्यक मंत्री स्मृति ईरानी बौद्ध समुदायानां विकासार्थं 25,200 कोटि रूप्यकाणां 38 परियोजनानाम् आधारशिलाम् आभासीय माध्यमेन स्थापितवती। अनया परियोजनया हिमाचल प्रदेशः, उत्तराखण्डः, अरुणाचल प्रदेशः, सिक्किमः, केन्द्रशासित प्रदेशः लद्दाख एतानि राज्यानि लाभान्वितानि भविष्यन्ति। धर्मशालायां क्रिकेट निकष स्पर्धायां भारतेन इंग्लैंड दलं पराजित्य भारतीय क्रिकेट परिषद इत्यस्य श्रेण्यां प्रथमं स्थानं लब्धम्। अस्यां श्रेण्यां ऑस्ट्रेलिया दलं द्वितीय स्थानं वर्तते। भारत दलम् अधुना क्रिकेट क्रीडायाः 3 प्रारूपेषु शीर्षत्वं भजते। अरुणाचल प्रदेशस्य पापुमपारे जनपदस्य गोल्डन जुबली क्रीडाङ्गणे विहिते 77तमे राष्ट्रीय पादकन्दुक प्रतिस्पर्धायाः अन्तिमे द्वन्द्वे खेवा क्षेत्रदलेन गोवा दलं 1-0 इत्यङ्कान्तरालेन पराजित्य सन्तोष चषक प्रतिस्पर्धा विजिता। अमुं रोमाञ्चकं द्वन्द्वं द्रष्टुं 5,000 प्रशंसकाः क्रीडाङ्गणे उपस्थिताः आसन्। सेवाक्षेत्रदलस्य क्रीडकः सयाद बिन अब्दुल कादिरः अस्यां स्पर्धायां सर्वश्रेष्ठ क्रीडकत्वेन चितः इति वार्ताः।